धन्यवाद शारदा प्रसाद अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितम् पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम् धन्यवाद वेल चैंटेड धन्यवाद जयलक्ष्मी बाबजी भगिनी हां भगिनी अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितम् Here only these two b are in mahaprana others are all alpaprana so you cannot say balam oh, sorry okay tadasmagam ta is also alpaprana so yes sir. And once again yeah aparyaptam tadasmagam balam bhishma api rakshitam That's what. Clearly, the difficulty is that we should be careful to chant it correctly. With the, wherever alpa prana is there, only alpa prana. Okay, sir. That okay. is the care we need to while chanting. Okay, sir. Paryaptan tvitame tesham balam bhimabhirakshitam. Paryaptan vitame tesham. बलं भीमाभिरक्षितं पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितं धन्यवाद प्लीज प्लीज बी केयरफुली यू मस्ट चैंट दिस श्लोका यस सर यस यस मैम थैंक्स पंकजा तुलसीराम भगिनी यस यस मैम कैन आई स्टार्ट अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितम् अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितम् अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितम् पर्याप्तं त्वितमेतेषां बलं भीमाभिरक्षितम् पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम् पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम् गुड गुड उत्तमं वेल चैंटेड थैंक यू पद्मदानी भगिनी अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितं पद्मदानी भगिनी श्रीराम अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं
अपर्याक्तं तदस्माकं बलं भीष्माभिरक्षितम्। नेक्स्ट लाइन। पर्याक्तं त्विदमेतेषां बलं भीष्माभिरक्षितम्। पर्याक्तं त्विदमेतेषां बलं भीष्माभिरक्षितम्। In the second, fourth pada, second line, it is Bhima Bhirakshita. In the first line, it is Bhishma Bhirakshita. Second line, it is Bhima Bhirakshita. Can you chant once again? Sri Ram. Sri Ram. I was not able to unmute. Can you repeat again? Paryaptan tvidametesham balam bhimabhirakshitam. Paryaptan tvidametesham balam bhishmabhirakshitam. Be careful. Yes, it's bhimabhirakshitam. Bhimabhirakshitam. Yes. You cannot interchange those two names because they are entirely different people. Okay. One more person. Batmadani Bagini. Yes, madam. I was not able to unmute previously. Don't give any reason, Bagini. You can recite now. Okay. Aparyaptam tatasmakam balam bhishma bhirakshitam. अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं। पर्याप्तं त्वितमेतेषां बलं भीमाभिरक्षितं। पर्याप्तं त्वितमेतेषां बलं भीमाभिरक्षितं। पर्याप्तं त्वितमेतेषां त्वितमेतेषां पर्याप्तं त्वितमेतेषां पर्याप्तं त्वितमेतेषां बलं भीमाभिरक्षितम्। वेल चैंटेड। उत्तम। गीता भगिनी। गीता एन एस। हियर हियर आई अयनेषु च सर्वेषु अयनेषु च सर्वेषु अयनेषु च सर्वेषु यथा पागमवस्थिताः यथा पागमवस्थिताः। Here we have marked it with blue color. They are all in Mahaprana. यथा पागमवस्थिताः यथा पागमवस्थिताः यथा भागमवस्थिताः अवस्थिताः भीष्ममेवाभिरक्षितु भीष्ममेवाभिरक्षन्तु। Here this bha is mahaprana, so you must pronounce it as mahaprana only. भीष्ममेवाभिरक्षन्तु। We can practice that, this mahaprana. Bhavantas sarva evahi. Yeah, we can practice this mahaprana, this bha, tha, etc. So they are to be pronounced with more stress. Here, in this bhavantas sarva, there is a visarga followed by sa. So you'll get the effect of a double sa. Bhavantah sarva evahi, like that. Oh, thank you. Okay, dhanyavadaha. Dhanyavadaha. Sarangi Mohadaya.
अयनेषु च सर्वेषु अयनेषु च सर्वेषु अयनेषु च सर्वेषु यथा भागमवस्थिताः यथा भागमवस्थिताः यथा भागमवस्थिताः दिस था आल्सो इज अ मा प्रोनाउन यथा भागमवस्थिताः यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु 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 भवन्तः सर्वैव हि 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 धन्यवादः उत्तमम् पंकजवल्ली भगिनी अयनेषु च सर्वेषु यथा भागमवस्थिताः अयनेषु च सर्वेषु यथा भागमवस्थिताः अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्वैव हि भीष्ममेवाभिरक्षन्तु भवन्तः सर्वैव हि भीष्ममेवाभिरक्षन्तु भवन्तः सर्वैव हि भवन्तः सर्वैव हि भवन्तः सर्वैव हि because it is ह्रस्व there so ह्रस्व so we must stop there evahi dhanyavadaga dhanyavadaga uttama evahi uttama uttama shailaja bagini ayaneshu cha sarveshu yatha bhagam avasthitah shailaja bagini ha bagini ayaneshu cha sarveshu यथा भागमवस्थिताः अयनेषु च सर्वेषु यथा भागमवस्थिताः अवस्थिताः वस्थिताः स्थि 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 वस्थिताः यस् भीष्ममेवाभिरक्षन्तु भवन्तः सर्वैव हि भीष्मवेवाभिरक्षन्तु भवन्तः सर्वैव हि भीष्मवेवाभिरक्षन्तु भवन्तः सर्वैव हि सर्वैव हि सर्वैव हि दिस इज ह्रस्व स्टॉप स्टॉप देयर डोंट एलोंगेट इट ओके वेल चैंटेड आर विजयलक्ष्मी भगिनी अयनेषु च सर्वेषु यथा भागमवस्थिताः आर विजयलक्ष्मी भगिनी अयनेषु च सर्वेषु यथा भागमवस्थिताः वन्स अगेन अयनेषु च सर्वेषु यथा भागमवस्थिताः यथा भागमवस्थिताः यथा भागमवस्थिताः ताः यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्वैव हि भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि ओके हियर यथा भागमवस्थिताः यथा भागमवस्थिताः यथा
ताह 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 यथा बागम अवस्थिताः यस करेक्ट उत्तमम चैंटेड उमा राघवेंद्र राव भगिनी हां भगिनी अयनेषु च सर्वेषु यथा भागम अवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि अयनेषु च सर्वेषु यथा भागम अवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि धन्यवाद वन मोर पर्सन महनीय भगिनी अयनेषु च सर्वेषु अयनेषु च सर्वेषु यथा भागम अवस्थिताः यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि धन्यवादः धन्यवादः चैंटेड बाय चैंटेड फॉर द नेक्स्ट श्लोक रमा रघुनाथ भगिनी आम आम भगिनी तस्य संजनयन् हर्षम् तस्य संजनयन् हर्षम् तस्य संजनयन् हर्षम् तस्य संजनयन् हर्षम् कुरु वृद्धः पितामहः कुरु वृद्धः पितामहः कुरु वृद्धः पितामहः हियर विसर्गा इज फॉलोड बाय पा So there will be if sound will be there. Kuru vriddhah pitamahah. Kuru vriddhah pitamahah. Kuru vriddhah pitamahah. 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 Kuru vriddhah pitamahah. सिंहनादौ विनद्योच्चैः सिंहनादौ विनद्योच्चैः सिंहनादौ विनद्योच्चैः शङ्खं दध्मौ प्रतापवान् शङ्खं दध्मौ प्रतापवान् शङ्खं दध्मौ प्रतापवान् दध्मौ इति से महाप्रण शङ्खं दध्मौ शङ्खं दध्मौ प्रतापवान् शङ्खं दध्मौ प्रतापवान् यू कैन प्रैक्टिस दैट दध्मौ दध्मौ यस अनुराधा भगिनी तस्य संजनयन् हर्षम् तस्य संजनयन् हर्षम् तस्य संजनयन् हर्षम् गुरु वृद्धः पितामहः गुरु वृद्धः पितामहः गुरु वृद्धः पितामहः सिंहनादौ विनद्योच्चैः सिंहनादौ विनद्योच्चैः सिंहनादौ विनद्योच्चैः शङ्खं दध्मौ प्रतापवान् शङ्खं दध्मौ प्रतापवान् शङ्खं दध्मौ प्रतापवान् वेरी गुड वेल वेल चैंटेड धन्यवादः निर्मला भगिनी हां आम्
tassa sanjanana harsham guru ruddhah pitamaha tassa sanjanayana harsham guru ruddhah pitamaha सिंहनादं विनद्यो चैः शङ्खं दद्मौ प्रतापवान् सिंहनादं विनद्यो चैः शङ्खं दद्मौ प्रतापवान् ओके धन्यवादः आई विल चैंट देन यू विल चैंट ओके ओके तस्य संजनयन् हर्षं गुरुवृद्धः पितामहः संजनयन् हर्षं नागपद्मजा भगिनी हाँ भगिनी हरि ओम भगिनी तस्य संजनयन् हर्षं कुरु वृद्धः पितामहः तस्य संजनयन् हर्षं कुरु वृद्धः पितामहः वन्स मोर तस्य संजनयन् हर्षं कुरु वृद्धः पितामहः सिंहनादौ विनद्योच्चैः शङ्खं दद्मौ प्रतापवान् हरि ओम् हरि ओम् सर् नेट्वर्क् प्राब्लम् सिंहनादं विनद्योच्चै शङ्खं दद्मौ प्रतापवान् सिंहनादं विनद् सत्यप्रकाश महोदय तस्य संजनयन् हर्षं कुरु वृद्धः पितामहः तस्य संजनयन् हर्षं कुरु वृद्धः पितामहः तस्य संजनयन् हर्षं कुरु वृद्धः पितामहः सिंहनादौ विनद्योच्चैः शङ्खं दद्मौ प्रतापवान् सिंहनादं विनद्योच्चैः शङ्खं दद्मौ प्रतापवान् सिंहनादं विनद्योच्चैः शङ्खं दद्मौ प्रतापवान् धन्यवादः बेर्चण्ड् उत्तमं बेर्चण्ड् सुभाषिनी भगिनी आम महोदय तस्य संजनयन् हर्षं कुरु वृद्धः पितामहः सिंहनादौ विनद्योच्चैः शङ्खं दद्मौ प्रतापवान् तस्य संजनयन् हर्षं कुरु वृद्धः पितामहः सिंहनादं विनद्योच्चैः शङ्खं दद्मौ प्रतापवान् विनद्योच्चैः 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 तस्य संजनयन् हर्षन् कुरु वृद्धः पितामहः सिंहनादं विनद्योच्चैः शङ्खं दद्मौ प्रतापवान् उषा भगिनी यस् मैडम तस्य संजनयन् हर्षं कुरु वृद्धः पितामहः सिंहनादं विनद्योच्चैः शङ्खं तद्मौ पिता प्रतापवान् तस्य संजनयन् हर्षं कुरु वृद्धः पितामहः सिंहनादं विनद्योच्चैः शङ्खं दद्मौ
प्रतापवान कुरु वृद्धा कुरु वृद्ध इफ नो इफ हाँ कुरु वृद्ध कुरु वृद्धा पितामह कुरु वृद्ध पितामह उत्तम उत्तम धन्यवाद का नाउ आई विल चैंट द थ्री श्लोकास अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितं अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य संजनयन् हर्षं कुरु वृद्धः पितामहः सिंहनादौ विनद्योच्चैः शङ्खं दध्मौ प्रतापवान् समापयामः ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्तिश्शान्तिश्शान्तिः धन्यवादः सर्वेभ्यः पुनः मिलामः धन्यवादः धन्यवादः महोदय हरिः ओं महोदय नमस्ते सर धन्यवादः महोदय धन्यवादः धन्यवादः